हरिः ओम् नमः सर्वेभ्यः। भाषापाकः प्रथमः इत्यस्य अद्य तृतीयः पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। भाषापाकः प्रथमः इत्यत्र पूर्वयोः वर्गयोः समासविचारः तथा च प्रश्नवाचकशब्दाः इति प्रकरणद्वयस्य अध्ययनं कृतम्। अद्य अग्रे सरामः। अस्याम् आवल्यां विद्यमानम् अग्रिमं प्रकरणं संख्याविचारः इति। तत्र आहत्य 9 पाठाः वर्तन्ते। एतेषां सर्वेषाम् अपि अद्य अध्ययनं कुर्मः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 80तमः पाठः संख्याशब्दानां लिङ्गस्य विषये कांश्चन बिन्दून् विवृणोति। तत्र मूलरूपेण संख्याशब्दानां लिङ्गम् अनुसृत्य प्रकारद्वयं कृतं वर्तते। प्रथमः प्रकारः विशेष्यनिघ्नसंख्याः इत्युक्ते ते संख्याशब्दाः येषां त्रिषु अपि लिङ्गेषु रूपाणि भवन्ति। समानानि भवन्ति उत भिन्नानि भवन्ति सः पृथक् विषयः, परन्तु रूपाणि भवन्ति। द्वितीयः भेदः नियतलिङ्गाः संख्यावाचकशब्दाः येषां विषये केवलम् एकस्मिन् एव लिङ्गे रूपाणि भवन्ति। पश्यामः, तत्र एक इत्यस्मात् आरभ्य 19 इति पर्यन्ताः संख्यावाचकशब्दाः विशेष्यनिघ्नाः सन्ति इत्युक्ते एतेषां त्रिषु लिङ्गेषु रूपाणि भवन्ति। So this Visheshya word says that the corresponding संख्यावाचक word is a विशेषण, अतः तस्य त्रिषु लिङ्गेषु विशेष्यम् अनुसृत्य रूपाणि भवितुम् अर्हन्ति। एक इति शब्दः तत्र नित्यम् एकवचने परन्तु त्रिषु अपि लिङ्गेषु एकः वृक्षः, एका माला, एकं फलं। द्वि इति शब्दः नित्यद्विवचने परन्तु त्रिषु लिङ्गेषु द्वौ वृक्षौ, द्वे माले, द्वे फले। त्रि इति शब्दः चतुर् इति शब्दः नित्यं बहुवचने परन्तु त्रिषु लिङ्गेषु त्रयः वृक्षाः, चत्वारः वृक्षाः, तिस्रः मालाः, चतस्रः मालाः। दिस् इस् नाट् स्त्र, दिस् इस् चतस्र, चतस्रः मालाः। त्रीणि फलानि, चत्वारि फलानि। एवमेव पञ्चन् 5 इत्यस्मात् आरभ्य 19 इति यावन्तः सर्वेपि शब्दाः नित्यं बहुवचने त्रिषु अपि लिङ्गेषु समानानि रूपाणि एतेषां भवन्ति। पञ्चवृक्षाः, पञ्चमालाः, पञ्चफलानि। 19 वृक्षाः, सो 19 इति नकारान्तः शब्दः, तस्य प्रथमा बहुवचनं 19 इति। 19 वृक्षाः, 19 मालाः, 19 फलानि। इत्यस्मात् अग्रे 20 इत्यस्मात् अग्रे 99 इति यावन्तः सर्वेपि संख्यावाचकशब्दाः नित्यस्त्रीलिङ्गवाचिनः तथा च एकवचनान्ताः सन्ति। 20 वृक्षाः, अस्मिन् वाक्ये 20 इति शब्दः स्त्रीलिङ्गे प्रयुज्यते, वृक्षाः इति शब्दः पुल्लिङ्गे अस्ति। वृक्षाः इति बहुवचनं, वी आर् टाकिङ्ग् अबौट् 20 ट्रीस्, परन्तु 20 इति शब्दः एकवचने एव मतिशब्दसदृशं रूपाणि भवन्ति। एवमेव 20 नद्यः, 20 फलानि, 30 वृक्षाः, 30 नद्यः, 30 फलानि, 99 वृक्षाः, 99 नद्यः, 99 फलानि। अनेन प्रकारेण एतेषां सर्वेषां शब्दानां प्रयोगः भवितुम् अर्हति। अस्मात् अग्रे 100 इति शब्दः पुल्लिङ्गे अपि भवितुमर्हति, नपुंसकलिङ्गे अपि भवितुमर्हति, परन्तु अयं नित्यम् एकवचने एव प्रयुज्यते। 100 वृक्षाः नो चेत् 100 वृक्षाः, 100 नद्यः नो चेत् 100 नद्यः,
शतः फलानि नो चेत् शतं फलानि उभयथा प्रयोगः साधुत्वं प्राप्नोति। अत्र कश्चन एकः सूक्ष्मः विषयः पूर्वमस्माभिः दृष्टम्। एक इत्यस्मात् नवदश इति यावन्तः संख्यावाचकशब्दाः त्रिषु अपि लिङ्गेषु प्रयुज्यन्ते, तत्र नवदश इति शब्दः नित्यं बहुवचने अस्ति। एतत् बहुवचनं शब्दस्य विषये अस्ति। नवदशन् इति शब्दः तत्र बहुवचने प्रयुज्यते। 19 इत्यस्य कृते यदि एकोनविंशतिः इति शब्दः प्रयोक्तव्यः, तर्हि सः विंशतिशब्दसदृशः नित्यस्त्रीलिङ्गवाची एकवचनान्तः एव। So you have to look at the word, not the number, but the word to decide the gender and to decide the multiplicity. So एकोनविंशतिः इत्यत्र विंशतिः इति शब्दः अन्ते विद्यते, अतः एकोनविंशतिः इति शब्दः विंशतिशब्दसदृशः एव नित्यस्त्रीलिङ्गवाची एकवचनान्तः च प्रयुक्तः दृश्यते। नवदशन् इति शब्दः तामेव संख्यां प्रदर्शयति, परन्तु नवदशन् इति शब्दः तु नित्यं बहुवचने त्रिषु अपि लिङ्गेषु प्रयुक्तः दृश्यते। अयमेव विषयः मुख्यरूपेण अस्मिन् पाठे चर्चितः वर्तते, परन्तु अत्र संख्याविषयस्य प्रथमः पाठः, अतः कांश्चन नूतनान् विषयान् अपि झटिति विवृणोमि। तत्र संख्याशब्दाः कथं लिख्यन्ते सर्वैः एव सम्यक् रूपेण अयं विषयः ज्ञातः। तत्र केषुचन स्थलेषु आकारादेशः भवति, द्वि इत्यस्य द्वा इति भवति, कुत्रचित् एक इत्यस्य एका इति भवति, त्रि इत्यस्य कुत्रचित् त्रय इति भवति, चतुर् इत्यस्य कुत्रचित् चतुः चतुष् इति परिवर्तनं भवति, पञ्च इत्यस्य पञ्चा इति भवति। एते सर्वे सूक्ष्माः बिन्दवः सम्यक् रूपेण स्मरणे स्थापनीयाः। केषुचन स्थलेषु एकस्याः एव संख्यायाः कृते भिन्नाः विकल्पाः वर्तन्ते। 74 इत्यस्य कृते चतुःसप्ततिः इति भवितुमर्हति, चतुस्सप्ततिः इति भवितुमर्हति। अग्रे गच्छामश्चेत् 19 इत्यस्य कृते नवदश, एकोनविंशतिः, ऊनविंशतिः, एकान्नविंशतिः इति भिन्नाः विकल्पाः सन्ति। एतेषां सर्वेषाम् अपि विकल्पानां सम्यक् ज्ञानम् अस्माभिः अवश्यं भवेत्। तादृशं ज्ञानं भवति चेदेव वाक्ये दोषः अस्ति वा, सम्यक् रूपेण वाक्यं कथं प्रयोक्तव्यं, संख्यावाचकशब्दानां प्रयोगः कथं भवति इत्यस्य सर्वस्य अध्ययनं सुलभं भवति। अतः अत्र स्पष्टीकरणस्य कृते कोऽपि विषयः नास्ति, केवलं करपत्रे एतासां सर्वासां संख्यानां सर्वाणि अपि नामानि प्रदर्शितानि वर्तन्ते। अनेनैव प्रकारेण यत्र शब्दानां त्रिषु अपि लिङ्गेषु रूपाणि भवन्ति, तत्र पुल्लिङ्गे किं रूपं, स्त्रीलिङ्गे किं रूपं, नपुंसकलिङ्गे किं रूपम्, एते सर्वेपि विषयाः अत्र अग्रिमे करपत्रे निर्दिष्टाः वर्तन्ते। सर्वैः अयमपि विषयः सम्यक् रूपेण ज्ञातः अस्ति। तत्र एकः एव सूक्ष्मः विषयः, त्रिशब्दस्य स्त्रीलिङ्गे षष्ठीबहुवचनस्य रूपं तिसृणाम्, तथैव चतुर्शब्दस्य चतसृणाम् इत्यत्र ऋकारस्य दीर्घः नास्ति। सामान्यरूपेण पितॄणां, मातॄणां, भ्रातॄणाम् एतेषु सर्वेषु अपि स्थलेषु ऋकारस्य दीर्घादेशे कृते षष्ठीबहुवचनस्य रूपं सिद्ध्यति, परन्तु तत्र केवलं त्रयः एव अपवादाः सन्ति। तिसृणाम् इत्यत्र ऋकारस्य दीर्घः न भवति, चतसृणाम् इत्यत्र अपि ऋकारस्य दीर्घः न भवति, तथा च नृ इति शब्दः अस्ति, संख्यावाचकः न, केवलम् अस्मिन् सन्दर्भे वदामि। नृ, नरः इत्यस्मिन् अर्थे ऋकारान्तपुल्लिङ्गः नृ इति शब्दः प्रयुज्यते। तस्य षष्ठी बहुवचने विकल्पेन दीर्घादेशे कृते नृणाम् उत नृणाम् इति उभयथा रूपं सिद्ध्यति। अयमेव लघुविषयः अत्र ज्ञेयः। तदनन्तरं पञ्चन् इत्यस्मात् आरभ्य षष्, सप्तन्, अष्टन् इत्येते सर्वेपि शब्दाः नित्यं बहुवचने प्रयुज्यन्ते, त्रिषु अपि लिङ्गेषु प्रयुज्यन्ते। त्रिषु अपि लिङ्गेषु एतेषां रूपाणि समानानि एव सन्ति, तानि सर्वाणि अत्र प्रदर्शितानि वर्तन्ते। अत्रापि अष्टन् इति शब्दस्य विषये अष्टवृक्षाः इति अपि साधु अस्ति।
अष्टौ वृक्षाः इत्यपि साधु अस्ति, उभयथा प्रयोगः भवितुम् अर्हति। षण्णाम् इति शब्दस्य विषये तत्र णकारद्वयं वर्तते, षण्णाम् इति प्रयोगः अस्ति। एते सर्वे सूक्ष्माः बिन्दवः अस्माभिः स्मरणे स्थापनीयाः। विंशति इति शब्दः नित्यं स्त्रीलिङ्गे मति शब्दसदृशः एकवचने प्रयुज्यते। विंशतिः, विंशतिं, विंशत्या इति रूपाणि भवन्ति। विंशतिः इति शब्दसदृशाः एव षष्टिः, सप्ततिः, अशीतिः, नवतिः इत्युक्ते किम्? एकषष्टिः, एकसप्ततिः, एकाशीतिः एतत् सर्वमपि अनेन एव क्रमेण। एवमेव त्रिंशत् इति शब्दः सरित् शब्दसदृशः स्त्रीलिङ्गे एकवचने एव प्रयुज्यते। तादृशम् एव चत्वारिंशत्, एकचत्वारिंशत्, पञ्चाशत्, एकपञ्चाशत् इति सर्वे शब्दाः अपि भवन्ति। शत इति शब्दः पुल्लिङ्गे नपुंसकलिङ्गे उभयथा तस्य प्रयोगः दृश्यते। एकवचने एव प्रयोगः अस्ति, तस्यापि सर्वाणि रूपाणि अत्र प्रदर्शितानि वर्तन्ते। अन्ते भास्कराचार्यैः विरचितः लीलावती इत्याख्यः यः ग्रन्थः, तत्र तैः महत्यः संख्याः कथं लेखनीयाः तस्मिन् विषये अपि कश्चन श्लोकः दत्तः अस्ति, प्रसिद्धः श्लोकः। तत्र द पवर्स ऑफ 10 तेषां सर्वेषां कानि नामानि कस्मिन् लिङ्गे एतेषां प्रयोगः भवति तत्सर्वं निर्दिष्टमस्ति। एक, दश, शत, सहस्र, अयुत इस् 10,000, लक्ष, प्रयुत, कोटयः क्रमशः, and then he keeps on enumerating अर्बुद, अब्ज, खर्व, निखर्व, महापद्म, शंकु, जलधि, अंत्य, मध्य, परार्ध इति दशगुणोत्तराः संख्याः, powers of 10. So 10 raised to 4, 5, 6 and so on. अनेन क्रमेण संख्यायाः स्थानानां 10th place, 100th place, 1000th place अनेन प्रकारेण संख्यायाः स्थानानां व्यवहारार्थं कृताः पूर्वैः एतदपि अत्र निर्दिष्टं वर्तते। एतत् किमपि भवतां पुस्तके नास्ति, परन्तु संख्याः इत्यस्य विषयस्य अध्ययनं यदा क्रियते तदा एते सर्वेपि विषयाः बहु प्रारम्भिकस्तरीयाः सन्ति, सर्वैः अवश्यं ज्ञेयाः। अतः मया एते सर्वे अत्र चर्चिताः वर्तन्ते। अनेन प्रकारेण अस्मिन् पाठे आदौ संख्याशब्दानां लिङ्गं, तदनन्तरं संख्यालेखनस्य विशेषाः, तदनन्तरं संख्याशब्दानां विभक्तिरूपाणि, अन्ते च महत्यः संख्याः कथं लेखनीयाः इत्येते सर्वेपि विषयाः अस्माभिः अधीताः। अत्रैव भाषापाकः प्रथमः अस्मिन् पुस्तके विद्यमानः 80तमः पाठः समाप्तः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 81तमः पाठः तथा च 82तमः पाठः, एतयोः युगपत् अध्ययनं कुर्मः। तत्र एतयोः पाठयोः संख्याशब्दानां द्वाभ्यां प्रकाराभ्याम् इत्युक्ते संख्येय तथा संख्यान इति द्वाभ्यां प्रकाराभ्यां प्रयोगः कथं भवति इत्यस्मिन् विषये चर्चा कृता अस्ति। किञ्चित् क्लिष्टः अयं विषयः। किमर्थमिति चेत् सामान्यरूपेण प्रान्तीयभाषासु आङ्ग्लभाषायां वा संख्याशब्दः इत्युक्ते किं, केवलं तत्र गणना इत्यस्य कृते एव तेषां प्रयोगः भवति। परन्तु संस्कृतभाषायां संख्याशब्दाः संख्येय तथा संख्यान इति उभयथा प्रयुक्ताः दृश्यन्ते। तत्र संख्येयप्रयोगः इत्युक्ते किम् इति चेत् सामान्यरूपेण संख्यावाचकाः शब्दाः येन प्रकारेण अस्माभिः प्रयुज्यन्ते, यथा किं 20 छात्राः सन्ति, 5 नद्यः सन्ति, 10 काकाः सन्ति। अनेन प्रकारेण you take a number and then you name an object whose count you are referring to, 20 people, 100 fruits, 2000 objects. अनेन प्रकारेण संख्याशब्दानां यः प्रयोगः सामान्यरूपेण सर्वासु अपि भाषासु कृतः दृश्यते, सः प्रयोगः
संख्येयप्रयोगः इति नाम्ना ज्ञायते। संख्याशब्दस्य गणनार्थं कृतः प्रयोगः, काउंटिंग और एन्यूमरेशन ऑफ इंडिविजुअल ऑब्जेक्ट्स संख्येयप्रयोगः इति नाम्ना ज्ञायते। सर्वेपि संख्यावाचकशब्दाः अवश्यं संख्येयम् इत्यस्मिन् अर्थे प्रयोक्तुं शक्यन्ते। द्वौ छात्रौ, पञ्च नद्यः, 20 काकाः, 30 फलानि, एतानि सर्वाणि सुपरिचितानि उदाहरणानि। अस्मिन् अर्थे यदा संख्यावाचकशब्दाः प्रयुज्यन्ते तदा तेषां लिङ्गम् अपि यथा अस्माभिः पूर्वं दृष्टं तथैव भवति। एक इति शब्दः नित्यम् एकवचने त्रिषु अपि लिङ्गेषु, द्वि इति शब्दः नित्यं द्विवचने त्रिषु अपि लिङ्गेषु, त्रि इत्यस्मात् आरभ्य नवदशम् इति शब्दाः नित्यं बहुवचने त्रिषु अपि लिङ्गेषु, 20 इत्यस्मात् अग्रे विद्यमानाः शब्दाः नित्यम् एकवचने एव प्रयुज्यन्ते, स्त्रीलिङ्गे एव प्रयुज्यन्ते। शत इति शब्दः पुल्लिङ्गे नो चेत् नपुंसकलिङ्गे भवति। अतः 20 जनाः इति प्रयोगः साधुत्वं न प्राप्नोति। 20 जनाः सन्ति इत्यपि 20 इति एकवचने एव प्रयोगः कर्तव्यः। एवमेव 30 वृक्षाः, शतानि फलानि इति प्रयोगाः साधुत्वं न प्राप्नुवन्ति। एतादृशः प्रयोगः संख्येय इति नाम्ना ज्ञायते। अस्मिन् प्रयोगे संख्याशब्दाः नित्यं विशेषणत्वेन प्रयुज्यन्ते। कः अर्थः? द्वि इति शब्दः अस्ति, तत्र नदी इत्यस्य विशेषणरूपेण यदि सः प्रयोक्तव्यः तर्हि वाक्ये नदी इति शब्दस्य या विभक्तिः सा एव विभक्तिः द्वि इति शब्दस्य कृते अपि प्रयुज्यते। द्वे नद्यौ स्तः, अहं द्वे नद्यौ अपश्यम्, द्वयोः अपि नद्योः मीनाः सन्ति। अत्र नद्योः इति प्रयोगः अस्ति, अतः द्वयोः इति प्रयोगः क्रियते। अनेनैव प्रकारेण अन्यानि बहूनि उदाहरणानि अत्र निर्दिष्टानि सन्ति। पञ्च ग्रन्थाः सन्ति, पञ्चभ्यः ग्रन्थेभ्यः ज्ञानं प्राप्तम्। I obtained the knowledge from 5 books. तत्र पञ्चग्रन्थेभ्यः ज्ञानं प्राप्तम् इति न वक्तव्यम्, ग्रन्थेभ्यः इति उच्यते, अतः पञ्चभ्यः ग्रन्थेभ्यः। एवमेव 15 जनाः सन्ति, अहं 15 जनान् पृच्छामि। जनान् इति द्वितीया बहुवचनं, दशन् इति शब्दस्य द्वितीया बहुवचनम् अपि तदेव दश इति, अतः 15 जनान् पृच्छामि। 15 जनैः एतत् कार्यं कृतं। 15 जनैः इति न भवति, 15 जनैः एतत् कार्यं कृतम्। अनेन प्रकारेण 20 इत्यस्मात् आरभ्य अग्रे एकवचने एव प्रयोगः। 20 छात्राः आसन्, 20 छात्रेभ्यः, छात्रेभ्यः इति चतुर्थी बहुवचने, अतः 20 इत्यस्य चतुर्थी एकवचनं 20 छात्रेभ्यः पुस्तकं दत्तवान्। 20 छात्रेषु नैपुण्यं वर्तते। शत इति शब्दस्य विषये शतं वृक्षाः सन्ति, शतस्य वृक्षाणां वनं, शतानां वृक्षाणां वनमिति नास्ति, शतस्य वृक्षाणां वनम्। एकवचने एव प्रयोगः, परन्तु विभक्तिः सा एव। शते वृक्षेषु फलानि सन्ति। अनेन प्रकारेण संख्येयम् इत्यस्मिन् अर्थे यत्र संख्यावाचकशब्दः प्रयुज्यते तदा नित्यं विशेष्यस्य या विभक्तिः सा एव विभक्तिः विशेषणस्य इत्युक्ते संख्यावाचकशब्दस्य अपि भवितुम् अर्हति। लिङ्गस्य विषये अपि सः नियमः अस्ति, परन्तु एक इत्यस्मात् आरभ्य नवदशन् इति यावन्तः शब्दाः एव त्रिषु लिङ्गेषु सन्ति, अतः तेषां विषये एव लिङ्गविशिष्टः नियमः अपि प्रयुज्यते। 20 इत्यस्मात् अग्रे केवलं स्त्रीलिङ्गे प्रयोगः, अतः तत्र लिङ्गविशिष्टः नियमः नास्ति, तत्र केवलं विभक्तिविशिष्टः नियमः एव वर्तते। एतत् सर्वं संख्येय इति प्रयोगस्य विषये अस्माभिः दृष्टम्। इदानीं क्लिष्टतरः विषयः संख्यानप्रयोगः इत्युक्ते किम् इति पश्यामः। तत्र संख्यान इति शब्दस्य अर्थः प्योर न्यूमरिक सेन्स और कार्डिनालिटी इति अस्ति।
यथा कश्चन समूहः अस्ति, अस्मिन् समूहे विद्यमानां पदार्थानां का संख्या, what is the number of objects in this set इति पृच्छामश्चेत् तत्र उत्तररूपेण केवलं संख्यावाचकः शब्दः दीयते. If I ask a question, what is the number of people in this group? The correct answer is just 20. 20 people iti न उच्यते. का संख्या, what is the number इति प्रश्नः क्रियते चेत् तत्र केवलं संख्यावाचकः शब्दः एव उत्तररूपेण दीयते. एतादृशः संख्याशब्दस्य शुद्धसंख्यारूपेण प्रयोगः without having the object following that number, अयं प्रयोगः संख्यानम् इति नाम्ना ज्ञायते. Using a संख्या word in a pure numeric sense without referring to a particular object. अयं गणः अस्ति, अस्य गणस्य का संख्या, तर्हि 20. तत्र गणे छात्राः सन्ति उत वृक्षाः सन्ति उत काकाः सन्ति इति विषयः भिन्नः. गणस्य का संख्या, तर्हि 20. तत्र केवलं 20 इति उत्तरं दीयते. अत्र संख्यानप्रयोगः अस्ति इति उच्यते. अस्मिन् सन्दर्भे अग्रे कस्य 20, सो a 20 of whom इति प्रश्ने कृते जनानां 20, काकानां 20, वृक्षाणां 20 इति उत्तरं भवितुम् अर्हति. अतः जनानां 20, a 20 of people, काकानां 20, a 20 of crows. अत्र 20 इति शब्दः मुख्यः अस्ति. अन्यरूपेण इत्युक्ते संख्येयरूपेण प्रयोगः यदा क्रियते तदा किं वदामः, 20 जनाः इति वदामः. तत्र जनाः इति मुख्यं, 20 इति केवलं तस्य विशेषणं. So 20 assumes a secondary role. People are main, whether they are 20 or 30 or 40 is an extra qualifier. एतत् संख्येय इत्यस्य विषये. संख्यान इत्यस्य विषये किं, 20 is the main point of discussion. जनानां 20 अस्ति इति गौणविषयः. वृक्षाणां 20 भवेत्, काकानां 20 भवेत्, 20 इति मुख्यम्. अनेन प्रकारेण using a संख्या word in a pure numeric sense without referring to a particular object इत्युक्ते केवलं 20 इति शब्दः अपि साधुत्वं प्राप्नोति. तत्र अग्रे जनानाम् इति वक्तुं शक्यते, काकानां, वृक्षाणां, नदीनाम् इति प्रयोगाः सम्भवन्ति. एतादृशः प्रयोगः संख्यान इति नाम्ना ज्ञायते. के संख्यावाचकशब्दाः संख्यानम् इत्यस्मिन् अर्थे प्रयोक्तुं शक्यन्ते इति चेत् 20 तथा च तदधिकाः संख्यावाचकशब्दाः. All numbers with 20 and above can be expressed as संख्यान. संख्येय इति रूपेण अपि प्रयोगः भवति. सो संख्येय इति रूपेण तु सर्वेषामेव संख्यावाचकशब्दानां प्रयोगः भवति. तेन सह संख्यान इति रूपेण 20 इत्यस्मात् अग्रे विद्यमानानां संख्यावाचकशब्दानां प्रयोगः भवति. तत्र महाभाष्ये आदशभ्यः संख्याः संख्येये वर्तन्ते, ततः ऊर्ध्वं संख्याने संख्येये च इति वाक्यम् अपि पाठितम् अस्ति. सो दिस इज द सिद्धांत. आदशभ्यः संख्याः, numbers which end in दश or before that. सो एक द्वि त्रि इत्यस्मात् आरभ्य दश, एकादश, द्वादश, त्रयोदश इति नवदश इति यावत्पर्यन्त सर्वेपि शब्दाः आदशभ्यः संख्याः. आदशभ्यः doesn't mean till 10. It means all the words that end in dasha or before that. नवदश इति यावन्तः सर्वेपि संख्याशब्दाः संख्येये इत्युक्ते केवलं 10 छात्राः, 10 जनाः अनेन प्रकारेण प्रयुज्यन्ते. ततः ऊर्ध्वं तदनन्तरं
संख्याने नो चेत् संख्येये इत्यस्मिन् अर्थे प्रयोगः भवति। जनानां 20, जनानां 100 इति उदाहरणम्। अत्र कः विशेषः इति चेत् संख्यानम् इत्यस्मिन् अर्थे संख्याशब्दानां 3 अपि वचनेषु प्रयोगः भवति। 20 इति शब्दः यद्यपि एकवचने एव अस्ति, तथापि सः नियमः केवलं संख्येयप्रयोगस्य विषये अस्ति। संख्यान शब्दस्य विषये 3 अपि वचनेषु रूपाणि भवन्ति। यथा जनानां 20, a 20 of people. Basically, there is one group which has 20 people. Jananam 20, 2 20s of people. Jananam 20, multiple 20s of people. अत्र 20 इत्यनेन यथा मया पूर्वमुक्तम् एकः गणः स्वीक्रियते. When you say there is a set of cardinality 20, you can have multiple such sets. Each set is being referred as 20. Whether it is of people or crows or trees or rivers is a separate discussion. The set is being referred as 20. तस्य 3 अपि वचनेषु रूपाणि सम्भवन्ति. जनानां 20, जनानां 20, जनानां 20 अनेन प्रकारेण प्रयोगाः भवन्ति. तर्हि कश्चन प्रयोगः संख्येयप्रयोगः नो चेत् संख्यानप्रयोगः इति कथं झटिति ज्ञातव्यम्. संख्यानप्रयोगे संख्यावाचकशब्दानाम् अन्वयः नित्यं षष्ठ्यन्तपदेन एव भवति. जनाः 20 इति वदामश्चेत् संख्येयप्रयोगः. The order doesn't matter. So जनाः 20 means 20 people. परन्तु जनानां 20 इति षष्ठीप्रयोगः यत्र दृश्यते तत्र संख्यानप्रयोगः अस्ति. So 20 is in the prathama and jananam is in the shashti. Jananam iti sambandham darshayati. Jananam 20 ityatra jananam iti shashtyantam padam 20 iti prathamaantena padena sah अन्वेति. अतः अत्र संख्यानप्रयोगः अस्ति इति स्पष्टीभवति. अनेनैव प्रकारेण नदीनां 100 इति अपरम् उदाहरणं. The 100 of the rivers, basically a group of 100 rivers इति आशयः. अतः आङ्ग्लभाषायां नो चेत् प्रान्तीयभाषासु a 20 of people, a 100 of rivers एतादृशाः प्रयोगाः सामान्यरूपेण न कृताः दृश्यन्ते. अतः तत्र संख्यान इत्यस्य अवगमने कश्चन क्लेशः जनैः अनुभूयते. परन्तु तत्र सम्यक् रूपेण संख्यान तथा संख्येय एतयोः मध्ये विद्यमानः भेदः, एतयोः प्रयोगः कथं करणीयः इति सर्वम् अवगम्यते चेत् तत्र कोऽपि सम्भ्रमः नैव उत्पद्येत. अन्ते एकः एव विषयः. अत्र भाष्यकारेण किमुक्तमस्ति? 20 इत्यस्मात् अग्रे विद्यमानाः संख्यावाचकशब्दाः संख्याने संख्येये च वर्तन्ते. अतः 1 इत्यस्मात् 19 इत्येतेषां शब्दानां संख्यानम् अस्मिन् अर्थे प्रयोगः न सम्भवति. सो जनानां 10 तादृशः प्रयोगः भवद्भिः लेखितुं शक्यते, परन्तु सः उचितः प्रयोगः नास्ति. जनानां 20 इति उचितः प्रयोगः, जनानां 10 इति अनुचितः प्रयोगः. 1 इत्यस्मात् आरभ्य 19 इति यावन्तः सर्वेपि संख्यावाचकशब्दाः केवलं संख्येय इत्यस्मिन् अर्थे एव प्रयुज्यन्ते. अन्ये सर्वे शब्दाः 20 इत्यस्मात् अग्रे संख्येय इत्यस्मिन् अर्थे नो चेत् संख्यान इत्यस्मिन् अर्थे प्रयुक्ताः दृश्यन्ते. एतत् सर्वमपि एतयोः द्वयोः पाठयोः मिलित्वा विवृतम् अस्ति. अत्रैव भाषापाकः प्रथमः अस्मिन् पुस्तके विद्यमानः 81तमः पाठः, 82तमः च पाठः समाप्तः. भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः
83तमः पाठः संख्याशब्दानां कर्मधारयसमासस्य विषये किञ्चित् प्रतिपादयति। तत्र सर्वप्रथमः मुख्यः विषयः संख्याशब्दानां सामान्यरूपेण कर्मधारयसमासः न सम्भवति। किं नाम कर्मधारयसमासः? विशेषणविशेष्ययोः यः समासः जायते, नीलं च तत्कमलं नीलकमलम्, एतादृशः कर्मधारयसमासः संख्याशब्दानां विषये न करणीयः। तत्र पाणिनिना दिक्संख्ये संज्ञायाम् इति सूत्रम् अपि दत्तमस्ति। यथा मया पूर्वस्मिन् वर्गे उक्तं, सूत्राणाम् अध्ययनं नापेक्षते, केवलं केषुचन स्थलेषु सूत्रसंख्या तथा च सूत्रं तस्य आनुपूर्वी इत्येव पुस्तके दत्तमस्ति, तदेव अहमपि पाठयामि। द्वितीयाध्यायस्य प्रथमपादस्य 50तममिदं सूत्रं दिक्संख्ये संज्ञायाम्। अनेन सूत्रेण किमुच्यते? संज्ञा, specific name like Saptarshi is a well-known name of a constellation. So तादृशान् विषयान् विहाय अन्येषु स्थलेषु संख्याशब्दानां कर्मधारयसमासः न भवति। अतः अहं 20 जनान् अपश्यम् इति साधुप्रयोगः नास्ति। We are trying to do a samasa between vimshati and jana. This is a karmadharya samasa and it is not allowed. विंशतिं जनान् इति पृथक् रूपेण लेखनीयम्। 10 बालैः पुस्तकं पठितम् इति अनुचितम्। 10 बालैः पुस्तकं पठितम्। 7 ककाराणाम् अध्ययनं कृतम् इति असाधु। यथा मया पूर्वस्मिन् वर्गे उक्तं, 7 तथा ककारः इत्येतयोः मध्ये समासः न सम्भवति। 7 ककाराणाम् अध्ययनं कृतम् इति वक्तव्यम्। 5 गृहेषु पण्डिताः निवसन्ति इति असाधु। 5 गृहेषु पण्डिताः निवसन्ति। संख्यावाचकशब्दस्य समासः इत्युक्ते कर्मधारयसमासः नैव करणीयः। इति उक्ते केषुचन ग्रन्थेषु एतादृशः समासः कृतः दृश्यते. So some scholars have used prayogas with such a samasa. तर्कसंग्रहे 16 पदार्थानाम् इति दृश्यते। अमरकोशे 27 मौक्तिकैः इति दृश्यते। अनेन प्रकारेण अन्यानि अपि कानिचन उदाहरणानि पुस्तके दत्तानि सन्ति। साहित्ये कुत्रचित् एतादृशाः समासाः कृताः दृश्यन्ते, तर्हि तेषां साधुत्वं कथं वक्तव्यम्? When some scholars have done these kind of prayogas which are against Panini's rules, the general trend in the grammarians is to somehow justify the correctness of that prayoga rather than outrightly saying that this is a wrong prayoga. अतः शिष्टैः इत्युक्ते पंडितैः, विद्वद्भिः यदि एतादृशः समासः कृतः अस्ति, तर्हि कथञ्चित् मध्यमपदलोपि समासः इति प्रकारेण तस्य समर्थनं क्रियते। सो 16 पदार्थाः इत्युक्ते किं? 16 संख्याङ्काः पदार्थाः इति उच्यते। 27 मौक्तिकाः इति किं? 27 संख्याङ्काः मौक्तिकाः इति उच्यते। So this is basically patchwork. केनचित् पंडितेन प्रयोगः कृतः, तेन कृतः प्रयोगः अनुचितः इति कथं वक्तव्यम्? So this is kind of a dilemma. So एतादृशं स्पष्टीकरणं दीयते। एतत् सर्वं बैकडोर अस्ति, साधुत्वं कष्टेन स्वीक्रियते, अतः अस्माभिः एतत् सर्वं किमपि उक्त्वा मयापि मध्यमपदलोपि समासः इत्यनेन तस्य स्पष्टीकरणं दीयते इति न वक्तव्यम्। अस्माभिः व्यस्तप्रयोगाः एव आश्रयणीयाः। 20 जनान् इत्यस्य स्थाने 20 जनां, 7 ककाराः इत्यस्य स्थाने 7 ककाराः, अनेन प्रकारेण प्रयोगः कर्तव्यः। केवलं संज्ञा अस्ति। What is a संज्ञा? A specific name. So सप्तर्षि is a name of a constellation. तत्र कर्मधारयसमासः अस्ति। सप्त चते ऋषयश्च सप्तर्षयः। एतादृशाः संज्ञावाचकशब्दाः अत्र कर्मधारयसमासे अनुमन्यन्ते।
तान् विहाय कर्मधारयसमासः संख्यावाचकशब्दैः न करणीयः अयमेव विषयः अत्र अस्मिन् पाठे चर्चितः वर्तते। अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 83तमः पाठः समाप्तः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 84तमः 85तमः च पाठः। एतयोः द्वयोः अपि पाठयोः मिलित्वा संख्याशब्दैः प्रायेण इत्युक्ते अप्रोक्सिमेट्लि इति निर्देशः कथं करणीयः अस्मिन् विषये द्वे पद्धति उक्ते स्तः। एतयोः मिलित्वा अत्र अध्ययनं कुर्मः। तत्र संख्यावाचकशब्दानां यत्र बहुव्रीहिसमासः क्रियते, यत्र पूर्वपदं तथा च उत्तरपदं द्वौ अपि संख्यावाचकशब्दौ स्तः, तर्हि तादृशः समासः संख्या उभयपद बहुव्रीहिसमासः। उभयपद, बोथ द पदास् आर संख्या उभयपद बहुव्रीहिसमासः इति नाम्ना ज्ञायते। अस्य समासस्य प्रयोगेण अप्रोक्सिमेट्लि इत्येतम् अर्थं दर्शयितुं शब्दाः सिद्ध्यन्ति। यथा द्वौ वा त्रयः वा, 2 or 3 इति अर्थः वक्तव्यः, तर्हि द्वि इति पूर्वपदं, 3 इति उत्तरपदं, तत्र डच् इति कश्चन प्रत्ययः विधीयते। एकत्रीकरणं कृत्वा द्वित्र 2 or 3 इति शब्दः सिद्ध्यति। द्वित्राः वृक्षाः, द्वित्रासु नदीषु, द्वित्राणां फलानां, सर्वासु अपि विभक्तिषु वचनेषु रूपाणि यथोचितं भवन्ति। एवमेव 3 or 4 इत्यत्र त्रयः वा चत्वारः वा, टाइपिंग मिस्टेक, त्रयः वा चत्वारः वा इत्यत्र 3 प्लस चतुर् प्लस अच इति समासान्तप्रत्ययः अस्ति। त्रिचतुर इति शब्दः सिद्ध्यति। त्रिचतुरान् वृक्षान् त्रिचतुराभ्यः नदीभ्यः अनेन प्रकारेण प्रयोगः विधीयन्ते। पंच वा षड् वा, तत्र पंचन् इति प्रातिपदिकं, षष् इति प्रातिपदिकं, पंचन् प्लस षष् प्लस डच् इति प्रत्ययः पंचश इति सिद्ध्यति। पंचशैः वृक्षैः पंचशाः नदीः, द्वितीया बहुवचनं, पंचशाः नदीः पंचषाणां फलानाम् अनेन प्रकारेण प्रयोगाः सिद्ध्यन्ति। अत्र अस्य समासस्य प्रयोगं कृत्वा प्रामुख्येन एते त्रयः एव शब्दाः सिद्ध्यन्ति, द्वित्र, त्रिचतुर तथा च पंचश। अन्येपि प्रयोगाः भवद्भिः कर्तुं शक्यन्ते, परन्तु भाषायां तेषां प्रयोगः न दृश्यते। भाषायां तु केवलम् एते त्रयः एव प्रयोगाः प्राचुर्येण पाठिताः प्रयुक्ताः वर्तन्ते, अतः एते अवश्यं स्मरणे स्थापनीयाः। एतेषु सर्वेषु अपि स्थलेषु समासस्य निर्माणम् अपि संभवति। So these are not technically the sankhya words. So the previous sutram dik sankhye samnyayam is not directly applicable over here. अतः अत्र द्वौ वा त्रीणि फलानि द्वित्र फलानि इति प्रयोगः भवितुमर्हति। एवमेव त्रिचतुरवृक्षाः पञ्चश नद्यः अनेन प्रकारेण प्रयोगाः सम्भवन्ति। This chatura word is quite confusing. तत्र त्रिचतुरजनाः इति केनचित् उच्यते चेत्, चतुर इत्युक्ते क्लेवर् जनाः इति अर्थः नास्ति। त्रिचतुरजनाः इत्यस्य त्रयः चतुराः जनाः इति अर्थः नास्ति। किमर्थं नास्ति? तत्र त्रयः इति शब्दस्य कर्मधारयसमासः न सम्भवति। यथा अस्माभिः पूर्वं दृष्टं, त्रयः जनाः त्रिजनाः इति न भवितुमर्हति। एवमेव अत्र त्रयः चतुराः जनाः इति यदि वक्तव्यं, तर्हि तत्र चतुरजन इति शब्दस्य त्रि इत्यनेन सह समासः न सम्भवति। अतः त्रिचतुरजनाः इत्यस्य अर्थः 3 or 4 people इत्येव ज्ञेयः।
अनेन प्रकारेण संख्योभयपद बहुव्रीहि समासेन द्वित्र त्रिचतुर पञ्चश इति त्रयः शब्दाः सिद्ध्यन्ति। एवमेव तत्र संख्योत्तरपद बहुव्रीहि समासः इति कश्चन वर्तते। अस्मिन् समासे केवलम् उत्तरपदं संख्यावाचकम् अस्ति। पूर्वस्मिन् समासे तु द्वे अपि पदे संख्यावाचके एव स्तः। अत्र अस्मिन् समासे केवलम् उत्तरपदं संख्यावाचकम् अस्ति। एतादृशः समासः अपि अप्राक्सिमेट्ली प्रायेण इति निर्देशं कर्तुं प्रयुज्यते। तत्रापि मुख्यरूपेण चत्वारि उदाहरणानि, चत्वारः प्रकाराः अस्माभिः ज्ञेयाः। नियर्ली 10 दशानां समीपे सन्ति। सो अप्राक्सिमेट्ली 10। अत्र केवलं दश इति एकः एव संख्यावाचकशब्दः अस्ति। पूर्वं किमासीत्? द्वौ वा त्रयः वा, बोथ नंबर्स वेर देयर। अत्र केवलम् एकः एव संख्यावाचकशब्दः। दशानां समीपे सन्ति ते। मे बी 11 12 on the upper side, maybe 8 9 on the lower side, either is okay. दशानां समीपे सन्ति ते। तत्र उप, नो चेत आसन्न, नो चेत अदूर, this is a typing mistake, this should be slash. उप or आसन्न or अदूर, any of these words combines with dash along with a pratyaya called dach, and we get forms upadash, आसन्नदश, अदूरदश। अनेन प्रकारेण उपदश, आसन्नदश, अदूरदश इति त्रयः अकारान्ताः शब्दाः approximately 10 अस्मिन् अर्थे प्रयुज्यन्ते। So उपदशाः वृक्षाः, how many trees are there? Around 10 trees are there. आसन्नदशासु नदीषु, अदूरदशानां फलानाम्। अनेन प्रकारेण प्रयोगाः सम्भवन्ति। एवमेव उपविंश, उपत्रिंश, उपचत्वारिंश अन्येपि एतादृशाः एव शब्दाः सिद्ध्यन्ति। If you want to strictly say larger than 10, दशेभ्यः अधिकाः सन्ति इति यदि वक्तव्यं, तर्हि अधिक इति पदेन तत्र समासः सम्भवति। Instead of उपदश और आसन्नदश और अदूरदश, we say अधिकदश। दशन् इति उत्तरपदं, डच् इति प्रत्ययः, तत्तु समानमेव, परन्तु अधिक इति शब्दः तत्र पूर्वपदरूपेण प्रयुज्यते। अधिकदश इति शब्दः सिद्ध्यति। दशाधिक is a separate word which is also valid, but we are not talking about that. अतः अत्र अधिकदशैः वृक्षैः, अधिकदशाः नदीः, अधिकदशेभ्यः फलेभ्यः अनेन प्रकारेण प्रयोगाः सन्ति। अधिकविंश, अधिकत्रिंश, अधिकचत्वारिंश इति अपि भिन्नानि उदाहरणानि। एतेषु सर्वेषु अपि स्थलेषु पुनरेकवारम् एते स्पष्टरूपेण संख्यावाचकशब्दाः न सन्ति। अतः अत्र समस्तपदस्य निर्माणम् अवश्यं सम्भवति। उपदश वृक्षाः। सो सेयिंग दश वृक्षाः इज नॉट करेक्ट, तत्र समासः न सम्भवति, परन्तु उपदश वृक्षाः इति भवितुमर्हति, अधिकदश वृक्षाः इति भवितुमर्हति। अनेन प्रकारेण अत्र एतयोः पाठयोः मिलित्वा द्वित्र, त्रिचतुर, पञ्चश, उपदश, आसन्नदश, अदूरदश, अधिकदश, अनेनैव प्रकारेण उपविंश, नो चेत् आसन्नविंश, अदूरविंश, नो चेत् अधिकविंश, एते भिन्नाः शब्दाः प्रायेण इत्यस्य कृते पाठिताः वर्तन्ते। अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 84तमः 85तमः च पाठः समाप्तः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 86तमः पाठः 200 इति शब्दस्य अर्थं विवृणोति।
तत्र द्विशतम् इत्युक्ते 200 द्विगुणितं शतम् इति सर्वैः ज्ञायते, परन्तु सः प्रयोगः अर्वाचीनः रीसेंट प्रयोगः एव अस्ति। प्राचीनैः द्विशतम् इति शब्दस्य प्रयोगः द्व्यधिकं शतं 2 + 100 102 इत्यस्मिन् अर्थे कृतः दृश्यते। So the word is overloaded. Dvishatam can also mean 102. The samasa is dvyadhikam shatam. Dvishatam can mean 200. The samasa is dvigunitam shatam. So anena prakarena ubhayatra madhyamapadalopi samasah eva asti. The middle pada gunita or adhika undergoes a lopa. So we say this is a madhyamapadalopi samasah, parantu tatra द्विगुणितं शतम, दिस इज अर्वाचीन प्रयोग, द्व्यधिकं शतम इज अ प्राचीन प्रयोग, उभयथा प्रयोगः शास्त्र रूपेण साधु अस्ति, परंतु इदानीन्तन काले टू अवॉइड द कंफ्यूजन एंड टू स्टे इन अकॉर्डेंस विद द करंट स्टाइल रूढ़िः फैशन, द्विशतम् इति शब्दः द्विगुणितं शतं 200 इत्यस्मिन् अर्थे एव इदानीन्तनकाले प्रयोक्तव्यः। 102 इत्यस्य कृते द्व्यधिकं शतम् इति व्यस्तः प्रयोगः एव इदानीन्तनकाले प्रयोक्तव्यः। द्विशतम् इति शब्दस्य विषये इतोपि किञ्चित् ज्ञेयम्। अयं शब्दः संख्यावाचकशब्दः अस्ति। संख्येयप्रयोगे एकवचने एव पुल्लिङ्गे नो चेत् नपुंसकलिङ्गे रूपाणि भवन्ति। संख्यान प्रयोगे त्रिषु अपि वचनेषु प्रयोगः भवितुमर्हति। जनानां द्विशतम्, अ 200 ऑफ पीपल, जनानां द्विशते, जनानां द्विशतानि। एवमेव त्रिशतं, चतुश्शतम् अनेन प्रकारेण सर्वेषाम् अपि शब्दानां विषये ज्ञेयम्। एतत् सर्वम् अस्मिन् पाठे चर्चितमस्ति। अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 86तमः पाठः समाप्तः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 87तमः पाठः शतमानः, शताब्दः, शताब्दी तथा शतकम् इति चतुर्णां शब्दानाम् अर्थस्य विवरणं ददाति। पश्यामः, ओन्ली 4 words and their meanings have been discussed. शतमान, शताब्दः, शताब्दी तथा शतकम्। कः अर्थः? शतमान इत्युक्ते शतस्य मानं यस्मिन् विद्यते। मानम इत्युक्ते रिस्पेक्ट, पूजा स्थानम। यस्मिन्, an entity which is considered a puja sthanam by more than 100 people or by 100 people. Shatasya manam yasmin vartate, an entity that is respected by 100 or more people is shatamanaha. So 100 is just a representative term. It need not be exact 100. बहुनाम अस्ति इति आशयः। अतः बहुनाम आदरस्थानं, पूजास्थानं यत्र वर्तते इत्युक्ते बहुजन गौरवपात्रीभूतः सः शतमानः। सो राजा विक्रमादित्यः शतमानः, कालिदासः शतमानः इति प्रयोगः संगच्छते। शताधिकैः जनैः तस्मिन् आदरः मन्यते इति आशयः। So Shatamana has nothing to do with century or 100 years or 100th year or anything. Shatamana इत्युक्ते बहुजन गौरव पात्रीभूतः इति आशयः। शताब्दः इत्युक्ते शततमः अब्दः, 100th year is called शताब्द। So कस्यचित् वर्षसमूहस्य शततमं वर्षं तस्य निर्देशः शताब्दः इति नाम्ना क्रियते। सो 2047 इति भारतस्य स्वातन्त्र्यस्य
शताब्दः। एवमेव षष्टितमः अब्दः षष्ट्यब्दः। So a set of say 60 years, the last of that will be called षष्ट्यब्द। तृतीयः शब्दः शताब्दी। शतस्य अब्दानां समाहारः, a group of 100 years इति शताब्दी। शताब्दः means 100th year. Shatabdi means a group of 100 years. So Shatasya Abdanam Samahara 1947 to 2047 iti Bharatasya Swatantrasya Shatabdi 100 years. 2000 इत्यस्मिन् वर्षे नूतना शताब्दी प्रारभते। 2000 इति वर्षं पूर्वस्याः शताब्देः शताब्दम्। So Shatabdi is a set of 100 years. The previous set of 100 years ends in 2000. So 2000 iti Shatabdam पूर्वस्याः शताब्देः शताब्दम्। अस्मिन्नेव सन्दर्भे शतकम् इति शब्दः अपि प्रयुज्यते। शतमवर्षाणि सेम् थिंग, परन्तु समाहारः इति तत्र सन्दर्भः नास्ति, जस्ट 100 years। शताब्दी इत्युक्ते किम्? शतस्य अब्दानां समाहारः, a group of 100 years। शतकम् इत्युक्ते शतं वर्षाणि, 100 years। 1947 तः 2047 इति भारतस्य स्वातन्त्र्यस्य शतकम् इति वदामः। एतत् सर्वं चिन्तनम् अस्मिन् पाठे किमर्थं कृतमस्ति इति चेत् 100th year, so शताब्द, शततमः अब्दः, 100th year, अस्मिन् अर्थे छात्रैः बहुत्र शतमान, नो चेत् शताब्दी, नो चेत् शतक इत्येते शब्दाः प्रयुज्यन्ते। तादृशः प्रयोगः असाधु अस्ति। 100th year इति वक्तव्यं चेत् शताब्द इत्येव शब्दः वक्तव्यः। अन्येषां शब्दानां भिन्नाः अर्थाः सन्ति इति अत्र आशयः वर्तते। अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 87तमः पाठः समाप्तः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 88तमः पाठः पूर्णप्रत्ययान्तशब्दैः समासः कथं सम्भवति इत्यस्मिन् विषये किञ्चित् विवृणोति। सो पूर्णप्रत्ययान्तशब्दैः समासनिर्माणं वस्तुतः सुलभम्। तृतीयः प्रश्नः इत्यत्र केवलं समासं कृत्वा तृतीयप्रश्नः इति वक्तुं शक्यते। पञ्चमः अध्यायः, पञ्चमाध्यायः। चतुर्थः पादः, चतुर्थपादः। So a simple कर्मधारय समास is possible. However, पूर्णप्रत्ययान्तशब्दैः सह यदा समासः भवति तदा कुत्रचित् some places पूर्णप्रत्ययस्य लोपः भवति। So शततमः अब्दः इति यदा समासः क्रियते तदा शततमाब्दः इति अवश्यं भवति। So there is no question about it. परन्तु शततम इत्यत्र विद्यमानः तम इति पूर्णप्रत्ययः तस्य कथञ्चित् लोपे कृते शत प्लस अब्द शताब्द इति शब्दः अपि सिद्ध्यति। पूर्वस्मिन्नेव पाठे शताब्दः इत्युक्ते 100th year इति शब्दः अस्माभिः अधीतः, तस्य इयं सिद्धिः वर्तते। शताब्दः इत्यत्र शततमः अब्दः इति विग्रहः, that tama somehow disappears. एवमेव शततमः अंशः शतांशः। So what is शतांश? 100th. How is this word derived? You take an object, make 100 parts and pick one of them. So shatatamah, 100th part of those parts. शततमः अंशः शतांशः इत्यत्र अपि तम इति प्रत्ययस्य लोपः कृतः दृश्यते। शततमाब्दः, शततमांशः एते अपि साधु प्रयोगः एव। So that is normal samasa. There is nothing to talk about that.
परन्तु तादृशाः प्रयोगाः विरलाः। विशिष्टरूपेण प्राचुर्येण के प्रयोगाः दृश्यन्ते इति चेत् शताब्दः, शतांशः एतादृशाः प्रयोगाः सन्ति। मल्लिनाथेन अपि कुमारसम्भवस्य व्याख्याने तत्र विद्यमानस्य एकस्य प्रयोगस्य विषये इदमेव स्पष्टीकरणं दत्तमस्ति. So in Kumarasambhava, there is a prayoga called Tribhaga. Tribhaga over here means Trutiyaha Bhagaha, third bhag. Iti atra ashayah asti. So he explains this. Trutiyaha Bhagaha Tribhagaha. So Trutiya ityatra vidyamanasya पूर्ण प्रत्ययस्य लोपं कृत्वा मूलः शब्दः त्रि इत्यनेन सह भाग इत्यस्य समासे कृते त्रिभाग इति शब्दः सिद्ध्यति. अतः संख्या शब्दस्य वृत्तिविषये पूर्णार्थत्वम् इष्यते इति तेन स्पष्टीक्रियते. Even if you have a prayoga like tribhaga, three is to be interpreted using a purana pratyaya. Puranarthatvam ishyate means we want to use puranarthatvam for interpreting these kind of prayogas. So atra shatamshaha, sahasramshaha, as we explained over here, ete api अन्ये प्रयोगाः सन्ति. अतः अत्र मल्लिनाथेन किं स्पष्टीकृतमस्ति? समासनिर्माणसमये केवलः संख्याशब्दः just 3 or just शत एतादृशः शब्दः अपि पूर्णप्रत्ययस्य अर्थे प्रयोक्तुं शक्यते. शततमः अब्दः शताब्दः इति सिद्ध्यति. एतादृशाः प्रयोगाः साहित्ये प्राचुर्येण दृश्यन्ते. अस्माभिः एतादृशाः प्रयोगाः कर्तुं शक्याः. So there is no direct sutram in Ashtadhyayi that justifies these kind of prayogas, but by merely looking at the frequency of such prayogas in the literature, the general consensus or the general guidance from the scholars is that अस्माभिः अपि एतादृशाः प्रयोगाः अवश्यं कर्तुं शक्यन्ते. षष्ठः भागः इत्यत्र षष् इति प्रातिपदिकेन सह एव समासे कृते षड्भागः, नो चेत् पञ्चाशत्तमः भागः, पञ्चाशद्भागः इत्यादयः भिन्नाः प्रयोगाः अपि अत्र सङ्गच्छन्ति. पुस्तके अन्यानि अपि कानिचन उदाहरणानि तत्र परिगणितानि वर्तन्ते. सर्वेषु अपि तेषु उदाहरणेषु पूर्णप्रत्ययान्तशब्दैः समासः कृतः अस्ति, परन्तु समस्तपदे केवलं संख्यावाचकः शब्दः दृश्यते. पूर्णप्रत्ययस्य कथञ्चित् तत्र लोपः कृतः अस्ति. अनेन प्रकारेण अस्मिन् पाठे पूर्णप्रत्ययान्तशब्दैः समासः कथं भवति इत्यस्मिन् विषये पूर्णप्रत्ययस्य लोपे कृते अपि समासः सम्भवति इति विषयः स्पष्टीकृतः अस्ति. अत्रैव भाषापाकः प्रथमः अस्मिन् पुस्तके विद्यमानः 88तमः पाठः समाप्तः. किञ्च अत्रैव अस्माकं प्रकरणानाम् आवल्यां विद्यमानं संख्याविचारः इति प्रकरणम् अपि समाप्तम्.